पठन कौशलम् अद्य आदर्शपुरुषः इति आदर्शपुरुषः श्रीरामः इति चतुर्थपाठस्य पठनाभ्यासं कुर्मः। जयश्री भगिनी नमस्ते भगिनी। नमस्ते भगिनी, आरंभ। चतुर्थः पाठः आदर्शपुरुषः श्रीरामः। वयं भारतदेशे निवसामः। तस्मात् वयं भारतीयाः स्मः। अस्माकं संस्कृतिः भारतीयसंस्कृतिः। रामायणं भारतीयसंस्कृतेः आकरः ग्रन्थः। अस्य रचयिता महर्षिः वाल्मीकिः। सम्यक् भगिनि, धन्यवादः भगिनि। अत्र भारतीय भार तावदेव भारतीय संस्कृति। सम्यक्। अग्रे श्रीनिवासन महोदय। राम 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 राम। चतुर्थ पाठ है आदर्श पुरुषः श्रीरामः। प्राचीन भारतस्य सुप्रसिद्ध नगरी अयोध्या। तत्र सूर्यवंशीयः दशरथो नाम राजा आसीत्। तस्य कुलगुरुः वसिष्ठः अमात्यश्च सुमन्त्रः आसीत्। दशरथस्य त्रिस्रः भार्याः आसन्। अग्रे पद्मनारायण महोदय। राम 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 राम। तथाश्च कौसल्या सुमित्रा कैकेयी च कौसल्यायाः सुतः श्रीरामः। लक्ष्मण शत्रुघ्नौ सुमित्रायाः तनयौ। भरतः कैकेय्याः आत्मजः। कैकेय्याः आत्मजः। सम्यक्। अत्र आत्मजः अथवा सुतः पुत्रः इत्यस्य पर्यायपदानि पश्यन्तु। पुत्रः इत्यस्य सुतः तनयः आत्मजः इति पर्यायत्रयम् अस्ति, पर्यायपदत्रयम् अस्ति। धन्यवादः भगिनी। कोटा भगिनी। बाल्ये एव राम लक्ष्मणौ महर्षि विश्वामित्रेण सह योग याग्रक्षार्थं वनम् अगच्छताम्। तत्र रामः ताटकां सुबाहुं च अमार्यत। ततः श्रीरामः जनकस्य नगरीं गत्वा तत्र शिवचापं भक्त्वा सीतायाः पाणिम् अग्रहणात्। अत्र भङ्क्त्वा भङ्क्त्वा भङ्क्त्वा। सम्यक्। अग्रह्णात् अग्रहणात् अग्रह्णात्। अस्तु, सम्यक् भगिनि, धन्यवाद। निर्मला कृष्णन भगिनी।
पितुः आज्ञाः श्रीरामः सीतालक्ष्मणाभ्यां सह दण्डकारण्यम् आगच्छतः। तत्र सः अनेकानि कष्टानि अन्वभवत् रावणः सीताम् आपहरतु अपाहरत् सीतां वने वशेनावसरे रामः सीतान्वेषणावसरे रामः सुग्रीवस्य मैत्रीम् अलभत् सुग्रीवस्य क्लेशं परिहृत्य तद्वरा सीता सीतान्वेषणम् अकारयत् आज्ञया अगच्छत् आन अगच्छत् अहच्छत् परिहृत्य अस्तु। धन्यवादः भगिनी। धन्यवादः। अग्रे रामु महोदय। राम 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 राम। सुग्रीव सचिवः आञ्जनेयः समुद्रम् उल्लङ्घ्य लंका गत्वा सीतां दृष्ट्वा रामाय न्यवेदयत्। वानराणां सहायेन समुद्रे सेतोः निर्माणम् अकरोत् श्रीरामः। अन्ते रावणं हत्वा सीतया समं अयोध्यां प्रत्यागच्छत्। सम्यक्, धन्यवादः। अग्रे राधाकृष्णन् महोदय। सुग्रीव सचिव श्रीरामस्य पितृवाक्य परिपालन शौर्य भ्रातृ वात्सल्यादि गुणाः अनुसरण योग्याः सन्ति। रामाय रामभद्राय रामचन्द्राय वेदसे रघुनाथाय नाथाय सीतायाः पतये नमः। धन्यवादः। अधुना अहमेकवारं पठामि। चतुर्थः पाठः आदर्शपुरुषः श्रीरामः। वयं भारतदेशे निवसामः, तस्मात् वयं भारतीयाः स्मः। अस्माकं संस्कृतिः भारतीयसंस्कृतिः। रामायणं भारतीयसंस्कृतेः आकरः ग्रन्थः। अस्य रचयिता महर्षिः वाल्मीकिः। प्राचीनभारतस्य सुप्रसिद्धा नगरी अयोध्या। तत्र सूर्यवंशीयः दशरथो नाम राजा आसीत्। तस्य कुलगुरुः वसिष्ठः, अमात्यश्च सुमन्त्रः आसीत्। दशरथस्य तिस्रः भार्याः आसन्। ताश्च कौसल्या, सुमित्रा, कैकयी च। कौसल्यायाः सुतः श्रीरामः। लक्ष्मणशत्रुघ्नौ सुमित्रायाः तनयौ। भरतः कैकेय्याः आत्मजः। बाल्ये एव रामलक्ष्मणौ
महर्षि विश्वामित्रेण सह यागरक्षार्थं वनम् अगच्छताम्। तत्र रामः ताटकां सुबाहुं च अमारयत्। ततः श्रीरामः जनकस्य नगरीं गत्वा तत्र शिवचापं भंक्त्वा सीतायाः पाणिम् अगृह्णात्। पितुः आज्ञया श्रीरामः सीतालक्ष्मणाभ्यां सह दण्डकारण्यम् अगच्छत्। तत्र सः अनेकानि कष्टानि अन्वभवत्। रावणः सीताम् अपाहरत्। सीतान्वेषणावसरे रामः सुग्रीवस्य मैत्रीम् अलभत्। सुग्रीवस्य क्लेशं परिहृत्य तद्वारा सीतान्वेषणम् अकारयत्। सुग्रीवसचिवः आञ्जनेयः समुद्रम् उल्लङ्घ्य लङ्कां गत्वा सीतां दृष्ट्वा रामाय न्यवेदयत्। वानराणां साहाय्येन समुद्रे सेतोः निर्माणम् अकरोत् श्रीरामः। अन्ते रावणं हत्वा सीतया समं अयोध्यां प्रत्यागच्छत्। श्रीरामस्य पितृवाक्यपरिपालनशौर्यभ्रातृवात्सल्यादिगुणाः अनुसरणयोग्याः सन्ति। रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीतायाः पतये नमः। एवं रामायणस्य कथां संक्षिप्तरूपेण चतुर्थपाठे दत्तम्।